Spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh. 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 ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायकौ भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ याभ्यां विना न पश्यन्ते सिद्धा स्वान्तस्थमीश्वरम् वन्दे बोधमयं नित्यम् गुरुं शङ्कररूपिणम् यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते नीलाम्बुजश्यामलकोमलाङ्गम् सीता समारोपितवामभागम् पाणौ महासायकचारुचापम् नमामि रामम् रघुवंशनाथम् लाल देह लाली लसे अर्धरि लाल लंगूर वज्र देह दानव दलन जय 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 कपिसूर यत्र यत्र रघुनाथ कीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम् बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत्। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायण महामाला रत्नं वन्दे नीलात्मजम् शान्तं शाश्वतमप्रमेयं मनघं निर्वाणशान्तिप्रदम् ब्रह्मा शम्भुफणीन्द्रसेव्यमनिशं वेदान्तवेद्यं विभुम् रामाख्यं जगदीश्वरं सुरगुरुं मायामनुष्यं हरिं
वन्देऽहं करुणाकरं रघुवरं भूपालचूडामणिम् नान्या स्पृहा रघुपते हृदये स्मदीये सत्यं वदामि च भवानखिलान्तरात्मा भक्तिं प्रयच्छ रघुपुङ्गवनिर्भरां मे कामादिदोषरहितं कुरु मानसं च अतुलितबलधामं हेमशैलाभदेहं धनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि वातजातं नमामि. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Valmiki's Sundarkandam session. We have finished the 6 sargas. Tonight we enter Saptami Sarga. Those who want to volunteer, raise your hands. So let us see your hand is already on. Let's start with you. Saptama Sarga. Saveshmajalam balavam dadarsh सवेश्मजालं बलवान् ददर्श व्यासक्तवैदूर्यसुवर्णजालम् व्यासक्तवैदूर्यसुवर्णजालम् यथा महत्प्रावृषिमेघजालम् यथा महत्प्रावृषिमेघजालम् विद्युत्पिनध्वंसविहङ्गजालम् विद्युत्पिनध्वंसविहङ्गजालम् सवेश्मजालम् Varshaji, can you just tell me the tune? सवेश्मजालम् बलवान् ददर्श सवेश्मजालं बलवान् ददर्श व्यासक्तवैदूर्यसुवर्णजालं यथा महत्प्रावृषिमेघजालं विद्युत्पिनध्वंसविहङ्गजालम् सवेश्मजालम् बलवान् ददर्श व्यासक्तवैदूर्यसुवर्णजालम् यथा महत्प्रावृषिमेघजालम् विद्युत्पिनध्वंसविहङ्गजालम् निवेशनानां विविधाश्च only, right? It is. I don't have it on my print. Yeah, I have it as Vividhascha Shalaha. निवेशनानां विविधाश्च शालाः निवेशनानां विविधाश्च शालाः शङ्खायुधचापशालाः प्रधानशङ्खायुधचापशालाः मनोहराश्चापि पुनर्विशालाः मनोहराश्चापि पुनर्विशालाः दर्शवेश्मादृशु चन्द्रशालाः ददर्श वेश्मादृशु चन्द्रशालाः निवेशनानां विदिधाश्च शालाः प्रधानशङ्खायुधचापशालाः मनोहराश्चापि पुनर्विशालाः ददर्श वेश्मादृशु चन्द्रशालाः निवेशनानां विविधाश्च शालाः प्रधानशङ्खायुधचापशालाः मनोहराश्चापि पुनर्विशालाः ददर्श वेश्मादिषु चन्द्रशालाः गृहाणि नानावसुराजितानि गृहाणि नानावसुराजितानि देवासुरैश्चापि सुपूजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि सर्वैश्च दोषैः परिवर्जितानि
कपिर्ददर्श स्वबलार्जितानि कपिर्ददर्श स्वबलार्जितानि गृहाणि नानावसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्श स्वबलार्जितानि ग्रहाणि नानावसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्श स्वबलार्जितानि तानि प्रयत्नाभिसमाहितानि तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिव निर्मितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि ददर्श लङ्काधिपतेर्गृहाणि तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि ततो ददर्शोच्छ्रितमेघरूपम् ततो ददर्शोच्छ्रितमेघरूपम् मनोहरं काञ्चनचारुरूपम् मनोहरं काञ्चनचारुरूपम् रक्षोऽधिपस्यात्मबलानुरूपम् रक्षोऽधिपस्यात्मबलानुरूपम् गृहोत्तमं ह्यप्रतिरूपरूपम् गृहोत्तमौ ह्यप्रतिरूपरूपम् ततो ददर्शोच्छ्रितमेघरूपम् मनोहरं काञ्चनचारुरूपम् रक्षोऽधिपस्यात्मबलानुरूपम् गृहोत्तमौ ह्यप्रतिरूपरूपम् ततो ददर्शोच्छ्रितमेघरूपम् मनोहरं काञ्चनचारुरूपम् रक्षोऽधिपस्यात्मबलानुरूपम् गृहोत्तमं ह्यप्रतिरूपरूपम् महीतले स्वर्गमिव प्रकीर्णम् महीतले स्वर्गमिव प्रकीर्णम् श्रिया ज्वलन्तं बहुरत्नकीर्णम् श्रिया ज्वलन्तं बहुरत्नकीर्णम् नानातरुणाङ्कुसुमावकीर्णम् नानातरुणाङ्कुसुमावकीर्णम् गिरेरिवाग्रं रजसावकीर्णम् गिरेरिवाग्रौ रजसावकीर्णम् महीतले स्वर्गमिव प्रकीर्णम् श्रिया ज्वलन्तं बहुरत्नकीर्णम् नानातरुणाङ्कुसुमावकीर्णम् गिरेरिवाग्रौ रजसावकीर्णम् beautiful. महीतले स्वर्गमिव प्रकीर्णम् श्रिया ज्वलन्तं बहुरत्नकीर्णम् नानातरुणाङ्कुसुमावकीर्णम् गिरेरिवाग्रं व्रजसावकीर्णम् ललिता बालसुब्रह्मण्यम next 6 verses नारी प्रवेकैरिव दीप्यमानम्
नारी प्रवेकैरिव दीप्यमानम् तडिद्भिरम्भोधरमर्च्यमानम् तडिद्भिरम्भोधरमर्च्यमानम् हंसप्रवेकैरिव वाह्यमानम् हंसप्रवेकैरिव वाह्यमानम् श्रियायुतङ्खे सुकृतं विमानम् श्रियायुतङ्खे सुकृतं विमानम् नारी प्रवेकैरिव दीप्यमानम् तडिद्भिरम्भोदरमर्च्यमानम् हंसप्रवेकैरिव वाह्यमानम् श्रियायुतङ्खे सुकृतं विमानम् नारी प्रवेकैरिव दीप्यमानम् तडिद्भिरम्भोधरमर्च्यमानम् हंसप्रवेकैरिव वाह्यमानम् श्रियायुतङ्खे सुकृतं विमानम् यथा नगाग्रम् बहुधातु चित्रम् यथा नगाग्रम् बहुधातु चित्रम् यथा नभश्चग्रहचन्द्रचित्रम् यथा नभश्चग्रहचन्द्रचित्रम् ददर्शयुक्तीकृतचारुमेघचित्रम् विमानम् बहुरत्नचित्रम् तदर्शयुक्तीकृतचारुमेघचित्रम् विमानम् बहुरत्नचित्रम् यथा नगाग्रम् बहुधातु चित्रम् यथा नभश्चग्रहचन्द्रचित्रम् तदर्शयुक्तीकृतचारुमेघचित्रम् विमानम् बहुरत्नचित्रम्. Correct. So third and the fourth pada, no break, because that is Yuktikrita Charu Megha Chitram. Megha Chitram is one word, that's why. यथा नगाग्रम् बहुधातु चित्रम् यथा नभश्चग्रहचन्द्रचित्रम् ददर्शयुक्तीकृतचारुमेघचित्रम् विमानम् बहुरत्नचित्रम् महीकृता पर्वतराजिपूर्णाः महीकृता पर्वतराजिपूर्णाः शैलः कृता वृक्षवितानपूर्णाः शैलाः कृता वृक्षवितानपूर्णाः वृक्षाः कृताः पुष्पवितानपूर्णाः वृक्षाः कृताः पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णम् पुष्पं कृतं केसरपत्रपूर्णम् महीकृता पर्वतराजिपूर्णाः शैलाः कृता वृक्षवितानपूर्णाः वृक्षाः कृताः पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णम् महीकृता पर्वतराजिपूर्णाः शैलः कृता वृक्षवितानपूर्णाः वृक्षाः कृताः पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णम् कृतानि वेश्मानि च पाण्डुराणि कृतानि वेश्मानि च पाण्डुराणि तथा सुपुष्पाण्यपि पुष्कराणि तथा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि पुनश्च पद्मानि सकेसराणि वनानि चित्राणि सरोवराणि वनानि चित्राणि सरोवराणि कृतानि वेश्मानि च पाण्डुराणि तथा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि वनानि चित्राणि सरोवराणि
कृतानि वेश्मानि च पाण्डुराणि तथा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि वनानि चित्राणि सरोवराणि पुष्पाह्वयन्नाम विराजमानम् पुष्पाह्वयन्नाम विराजमानम् रत्नप्रभाभिश्च विघूर्णमानम् रत्नप्रभाभिश्च विघूर्णमानम् वेश्मोत्तमानामपि चोच्यमानम् भीष्मोत्तमानामपि चोच्यमानम् महाकपिस्तत्र महाविमानम् महाकपिस्तत्र महाविमानम् पुष्पाह्वयन्नाम विराजमानम् रत्नप्रभाभिश्च विघूर्णमानम् भीष्मोत्तमानामपि चोच्यमानम् महाकपिस्तत्र महाविमानम् पुष्पाह्वयन्नाम विराजमानम् रत्नप्रभाभिश्च विघूर्णमानम् वेश्मोत्तमानामपि चोच्यमानम् महाकपिस्तत्र महाविमानम् कृताश्च वैदूर्यमया विहङ्गाः कृताश्च वैदूर्यमया विहङ्गाः रूप्यप्रवालैश्च तथा विहङ्गाः रूप्यप्रबालैश्च तथा विहङ्गाः चित्राश्च नानावसुधैर्भुजङ्गाः चित्राश्च नानावसुभिर्भुजङ्गाः जात्यानुरूपास्तुरगाः शुभाङ्गाः जात्यानुरूपास्तुरगाः शुभाङ्गाः कैताश्च वैदूर्यमया विहङ्गाः रूप्यप्रबालैश्च तथा विहङ्गाः चित्राश्च नानावसुभिर्भुजङ्गाः जात्यानुरूपास्तुरगाः शुभाङ्गाः Full vihangaha bhujangaha full. It's not rastamatra. Thank you, Lalitama. Kritasha vaiduryamaya vihangaha रूप्य प्रवालैश्च तथा विहङ्गाः चित्राश्च नानावसुभैर्भुजङ्गाः जात्यानुरूपास्तुरगाः शुभाङ्गाः ललिताजी ललिता राजमहल जी are you there Lalita ma okay I think her connection disappeared Nikhila ji you can take over प्रवालजाम्बूनदपुष्पपक्षाः प्रवालजाम्बूनदपुष्पपक्षाः जिह्मपक्षाः जिम् first and then ह सलीलमावर्जितजिह्मपक्षाः सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव भान्ति पक्षाः कामस्य साक्षादिव भान्ति पक्षाः कृता विहङ्गा सुमुखा सुपक्षाः कृता विहङ्गा सुमुखाः सुपक्षाः प्रवालजम्बूनदपुष्पपक्षाः सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव भान्ति पक्षाः कृता विहङ्गा सुमुखाः सुपक्षाः गुड पक्षाः
प्रवालजाम्बूनदपुष्पपक्षाः सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव भान्ति पक्षाः कृता विहङ्गासु मुखासु पक्षाः नियुज्यमानाश्च गजासु हस्ताः नियुज्यमानाश्च गजासु हस्ताः सकेसराश्चोत्पलपत्रहस्ताः सकेसराचश्चोत्पलपत् केसराश्चोत्पल सकेस सकेसराश्चोत्पलपत्रहस्ताः बभूव देवी च कृता सुहस्ताः बभूव देवी च कृता सुहस्ताः लक्ष्मीस्तथा पद्मिनी पद्महस्ता लक्ष्मीस्तथा पद्मिनी पद्महस्ता one नियुज्यम minute. बभूव देवी च कृता सुहस्ता नो विसर्गा बभूव देवी च कृता सुहस्ता बभूव देवी च कृता सुहस्ता लक्ष्मीस्तथा पद्मिनी पद्महस्ता लक्ष्मीस्तथा पद्मिनी पद्महस्ता नियुज्यमानाश्च गजासु हस्ताः सकेसराश्चोत्पलपत्रहस्ताः बभूव देवी च कृता सुहस्ता लक्ष्मीस्तथा पद्मिनी पद्महस्ता नियुज्यमानाश्च गजासु हस्ताः सकेसराश्चोत्पलपत्रहस्ताः बभूव देवी च कृता सुहस्ता लक्ष्मीस्तथा पद्मिनी पद्महस्ता इतीव तद्गृहमभिगम्य शोभनम् इतीव तद्गृहमभिगम्य शोभनम् सविस्मयो नगमिव चारुकन्दरम् सविस्मयो नगमिव चारुकन्दरम् पुनश्च तत्परमसुगन्धिसुन्दरम् पुनश्च तत्परमसुगन्धिसुन्दरम् हिमात्यये नगमिव चारुकन्दरम् हिमात्यये नगमिव चारुकन्दरम् इतीव तद्गृहमभिगम्य शोभनम् सविस्मयो नगमिव चारुकन्दरम् पुनश्च तत्परमसुगन्धिसुन्दरम् हिमात्यये नगमिव चारुकन्दरम् इतीव तद्गृहमभिगम्य शोभनम् सविस्मयो नगमिव चारुकन्दरम् पुनश्च तत्परमसुगन्धिसुन्दरम् हिमात्यये नगमिव चारुकन्दरम् ततः सताङ्कपिरभिपत्य पूजिता पूजिताम् पूजिताम् ततस्यतां कपिरभिपत्य पूजिताम् चरन् पुरीं दशमुखबाहुपालिताम् चरन् पुरीं दशमुखबाहुपालिताम् अदृश्यताञ्जनकसुतां सुपूजिताम् अदृश्यतां जनकसुतां सुपूजिताम् सुदुःखितां पतिगुणवेगनिर्जिताम् सुदुःखितां पतिगुणवेगनिर्जिताम् ततः सतां कपिरभिपत्य पूजितां चरन् पुरीं दशमुखबाहुपालिताम् अदृश्यतां जनकसुतां सुपूजितां सुदुःखितां पतिगुणवेगनिर्जिताम् ततः सतां कपिरभिपत्य पूजिताम् चरन् पुरीं दशमुखबाहुपालिताम् अदृश्यतां जनकसुतां सुपूजिताम् सुदुःखितां पतिगुणवेगनिर्जिताम्
ततस्तदा बहुविधभावितात्मनः ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवर्त्मनः कृतात्मनो जनकसुतां सुवर्त्मनः अपश्यतो भवदति दुःखितं मनः अपश्यतो भवदति दुःखितं मनः सचक्षुषः प्रविचरतो महात्मनः न चक्षुषः प्रविचरत स चक्षुष स स स स- सचक्षुषः प्रविचरतो महात्मनः ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनक ट्यून् I missed the tune. the second third line you have taken tatastada ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवर्त्मनः अपश्यतो भवदति दुःखितं मनः सचक्षुषः प्रविचरतो महात्मनः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे सप्तमः सर्गः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे सप्तमः सर्गः ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवर्त्मनः अपश्यतो भवदति दुःखितं मनः सचक्षुषः प्रविचरतो महात्मनः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे सप्तमः सर्गः हरि ओम Tatsat. This Krupa, we have completed this chapter. Let's get into the next one, Sharanya. You will do the full chapter next time. Ashtama Sargaha. Satasya madhye bhavanasya संस्थितः ततस्य मध्ये भवनस्य संस्थितः महद्विमानं मणिरत्नचित्रितम् महद्विमानं मणिरत्नचित्रितम् प्रतप्तजाम्बूनदजालकृत्रिमम् प्रतप्तजाम्बूनदजालकृत्रिमम् ददर्श धीमान् पवनात्मजः कपिः तदर्श धीमान् पवनात्मजः कपिः स तस्य मध्ये भवनस्य संस्थितः महद्विमानं मणिरत्नचित्रितम् प्रतप्तजाम्बूनदजालकृत्रिमम् तदर्श जालकृत्रिमम् ददर्श धीमान् पवनात्मजः कपिः वेरी गुड सतस्य मध्ये भवनस्य संस्थितः महद्विमानं मणिरत्नचित्रितम् प्रतप्तजाम्बूनदजालकृत्रिमम् ददर्श धीमान् पवनात्मजः कपिः तदप्रमेय प्रतिकारकृत्रिमम् तदप्रमेय प्रतिकारकृत्रिमम् कृतं स्वयं साध्विति विश्वकर्मणा कृतं स्वयं साध्वीति विश्वकर्मणा दिवङ्गते वायुपथे प्रतिष्ठितम् दिवङ्गते वायुपथे प्रतिष्ठितम् व्यराजतादित्यपथस्य लक्ष्मतत् व्यराजतादित्यपथस्य लक्ष्मतत् तदप्रमेय प्रतिकारकृत्रिमम्
कृतं स्वयं साध्विति विश्वकर्मणा दिवङ्गते वायुपथे प्रतिष्ठितं पथस्य लक्ष्मतत्. Very good. तदप्रमेय प्रतिकार कृत्रिमं कृतं स्वयं साध्विति विश्वकर्मणा दिवङ्गते वायुपथे प्रतिष्ठितं व्यराजतादित्यपथस्य लक्ष्मतत् न तत्र किञ्चिन्न कृतं प्रयत्नतः. न तत्र किञ्चिन्न कृतं प्रयत्नतः. न तत्र किञ्चिन्न महार्घरत्नवत्. न तत्र किञ्चिन्न महार्घरत्नवत्. न ते विशेषान्यथा सुरेष्वपि. न ते विशेषानि यथा स्फुरेष्वपि. न तत्र किञ्चिन्न महाविशेषवत्. न तत्र किञ्चिन्न महाविशेषवत्. न तत्र किञ्चिन्न कृतं प्रयत्नतः. न तत्र किञ्चिन्न महार्घरत्नवत्. न ते विशेषानि यथा सुरेष्वपि. न तत्र किञ्चिन्न महाविशेषवत्. न तत्र किञ्चिन्न कृतं प्रयत्नतः. न तत्र किञ्चिन्न महार्घरत्नवत्. न ते विशेषानि यथा सुरेष्वपि. न तत्र किञ्चिन्न महाविशेषवत्. तपः समाधानपराक्रमार्जितम्. तपः समाधानपराक्रमार्जितम्. मनः समाधानविचारचारिणम्. मनः समाधानविचारचारिणम्. अनेकसंस्थानविशेषनिर्मितम्. अनेकसंस्थानविशेषनिर्मितम्. ततस्ततस्तुल्यविशेषनिर्मितम्. ततस्ततस्तुल्यविशेषनिर्मितम्. तपः समाधानपराक्रमार्जितम्. मनः समाधानविचारचारिणम्. अनेकसंस्थानविशेषनिर्मितम्. ततस्ततस्तुल्यविशेषनिर्मितम्. Very good. तपः समाधानपराक्रमार्जितम्. मनः समाधानविचारचारिणम्. अनेकसंस्थानविशेषनिर्मितम्. ततस्ततस्तुल्यविशेषनिर्मितम्. मनः समाधाय तु शीघ्रगामिनम्. मनः समाधाय तु शीघ्रगामिनम्. दुरासदं मारुततुल्यगामिनम्. दुरासदं मारुततुल्यगामिनम्. महात्मनां पुण्यकृतां महर्धिनाम्. महात्मनां पुण्यकृतां महार्धिनाम्. यशस्विनामग्र्यमुदामिवालयम्. यशस्विनामग्र्यमुदामिवालयम्. यशस्विनामग्र्य is one word. यशस्विनामग्र्यमुदाभिमालयम्. मनः समाधाय तु शीघ्रगामिनम्. दुरासदं मारुततुल्यगामिनम्. महात्मनं पुण्यकृतां महर्धिनाम्. यशस्विनामग्र्यमुदामिवालयम्. मनः समाधाय तु शीघ्रगामिनम्. दुरासदं मारुततुल्यगामिनम्.
महात्मनां पुण्यकृतां महर्धिनां यशस्विनामग्र्यमुदामिवालयम् विशेषमालम्ब्य विशेषसंस्थितम् विशेषमालम्ब्य विशेषसंस्थितम् विचित्रकूटं बहुकूटमण्डितम् विचित्रकूटं बहुकूटमण्डितम् मनोभिरामं शरदिन्दुनिर्मलम् मनोभिरामं शरदिन्दुनिर्मलम् विचित्रकूटं शिखरं गिरेर्यथा विचित्रकूटं शिखरं गिरेर्यथा विशेषमालाम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितम् मनोभिरां शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यथा विशेषमालम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यथा वहन्ति यत्कुण्डलशोभितानना वहन्ति यत्कुण्डलशोभितानना महाशना व्योमचरा निशाचराः महाशना व्योमचराणि शाचराः विवृत्तविध्वस्तविशाललोचना विवृत्तविध्वस्तविशाललोचना महाजवा भूतगणा सहस्रशः महाजवा भूतगणाश्च सहस्रशः वहन्ति यत्कुण्डलशोभितानना महाशनां व्योमचराणि शाचराः विवृत्तविध्वस्तविशाललोचना महाजवा भूतगणाः सहस्रशः वहन्ति यत्कुण्डलशोभितानना महाशना व्योमचरा निशाचराः विवृत्तविध्वस्तविशाललोचना महाजवा भूतगणा सहस्रशः वसन्तपुष्पोत्करचारुदर्शनम् वसन्तपुष्पोत्करचारुदर्शनम् वसन्तमासादपि चारुदर्शनम् वसन्तमासादपि चारुदर्शनम् सपुष्पकं तत्र विमानमुत्तमम् सपुष्पकं तन्त्रविमानमुत्तमम् न तन्त्र तत्र सपुष्पकं तत्र विमानमुत्तमम् ददर्श तद्वानरवीरसत्तमः ददर्श तद्वानरवीरसत्तमः वसन्तपुष्पोत्करचारुदर्शनम् वसन्तमासादपि चारुदर्शनम् सपुष्पकं तत्र विमानमुत्तमम् ददर्श तद्वानरवीरसत्तमः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिः आदिकाव्ये वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे अष्टमः सर्गः सुन्दरकाण्डे अष्टमः सर्गः हरि ओम् तत्सत् Say that line on your
ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे अष्टमः सर्गः। हरि Excellent. Thank you, my dear. वसन्तपुष्पोत्करचारुदर्शनम् वसन्तमासादपि चारुदर्शनम् सपुष्पकम् तत्र विमानमुत्तमम् ददर्श तद्वानरवीरसत्तमः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे अष्टमः सर्गः हरि ओम तत्सत्. It is Krupa. We have completed this sarga as well. Let's get into the next sarga. Lalitama, Navamas sargah. तस्यालयवरिष्ठस्य मध्ये विमलमायतम् तस्यालयवरिष्ठस्य मध्ये विमलमायतम् ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः तस्यालयवरिष्ठस्य मध्ये विमलमायतम् ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः तस्यालयवरिष्ठस्य मध्ये विमलमायतम् ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः अर्धयोजनविस्तीर्णमायतं योजनं महत् अर्धयोजनविस्तीर्णमायतं योजनं महत् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम् भवनौ राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम् अर्धयोजनविस्तीर्णमायतं योजनं महत् भवनौ राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम् अर्धयोजनविस्तीर्णमायतं योजनं महत् भवनौ राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम् मार्गमाणस्तु वैदेहीं सीतामायतलोचनाम् मार्गमाणस्तु वैदेहीं सीतामायतलोचनाम् सर्वतः परिचक्राम हनुमानरिसूदनः सर्वतः परिचक्राम हनुमानरसिसूदनः मार्गमाणस्तु वैदेहीं सीतामायतलोचनाम् सर्वतः परिचक्राम हनुमानरिसूदनः मार्गमाणस्तु वैदेहीं सीतामायतलोचनाम् सर्वतः परिचक्राम हनुमानरिसूदनः उत्तमं राक्षसावासं हनुमानवलोकयन् उत्तमौ राक्षसावासौ हनुमानवलोकयन् आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् उत्तमौ राक्षसावासं हनुमानवलोकयन् आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् उत्तमं राक्षसावासं हनुमानवलोकयन् आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् चतुर्विषाणैर्द्विरदैस्त्रिविषाणैस्तथैव च चतुर्विषाणैर्द्विरदैस्त्रिविषाणैस्तथैव च परिक्षिप्तमसम्बाधौ रक्ष्यमाणमुदायुधैः परिक्षिप्तमसम्बाधं रक्षमाणमुदायुधैः चतुर्विषाणैर्द्विरदैस्त्रिविषाणैस्तथैव च परिक्षिप्तमसम्बाधं रक्षमाणमुदायुधैः चतुर्विषाणैर्द्विरदैस्त्रिविषाणैस्तथैव च परिक्षिप्तमसम्बाधौ रक्ष्यमाणमुदायुधैः राक्षसीभिश्च पत्नीभिरावणस्य निवेशनम् राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम्
आहृताभिश्च विक्रम्य राजकन्याभिरावृतम् आरुताभिश्च विक्रम्य राजकन्याभिरावृतम् राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् आरुताभिश्च विक्रम्य राजकन्याभिरावृतम् राक्षसीभिश्च पत्नीभिरावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतम् तन्नक्रमकराकीर्णन्तिमिङ्गिलझषाकुलम् तन्नक्रमकराकीर्णम् मिङ्गिलजुषाकुलम् वायुवेगसमाधूतम् पन्नगैरिव सागरम् वायुवेगसमाधूतं पन्नगैरिव सागरम् तन्नक्रमकराकीर्णम् किमिङ्गिलजशाकुलम् वायुवेगसमाधूतं पन्नगैरिव सागरम् तन्नक्रमकराकीर्णन्तिमिङ्गिलझषाकुलम् वायुवेगसमाधूतम् पन्नगैरिव सागरम् या हि वैश्रवणे लक्ष्मीर्या चन्द्रे हरिवाहने या हि वैश्रवणे लक्ष्मीर्या चन्द्रे हरिवाहने सा रावणगृहे रम्या नित्यमेवानपायिनी सा रावणगृहे रम्या नित्यमेवानपायिनी या हि वैश्रवणे लक्ष्मीर्या चन्द्रे हरिवाहने सा रावणगृहे रम्या नित्यमेवानपायिनी या हि वैश्रवणे लक्ष्मीर्या चन्द्रे हरिवाहने सा रावणगृहे रम्या नित्यमेवानपायिनी या च राज्ञः कुबेरस्य यमस्य वरुणस्य च या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वारिद्धिरक्षो गृहेष्विह तादृशी तद्विशिष्टा वा रिद्धिरक्षोद्गृहेष्वः या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वा रिद्धिरक्षो गृहेष्वः या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वारिद्धिरक्षो गृहेष्विह तस्य हर्म्यस्य मध्यस्थवेश्म चान्यत् सुनिर्मितम् तस्य हर्म्यस्य मध्यस्थवेश्म चान्यत् सुनिर्मितम् Say again. तस्य हर्म्यस्य मध्यस्थवेश्म चान्यत् सुनिर्मितम् बहुनिर्यूह संयुक्तं ददर्श पवनात्मजः बहुनिर्यूह संयुक्तौ ददर्श पवनात्मजः तस्य हर्म्यस्य मध्यस्थवेश्म चान्यत् सुनिर्मितम् बहुनिर्यूह संयुक्तं ददर्श पवनात्मजः संयुक्तं अच्छा बहुनिर्यूह संयुक्तं ददर्श पवनात्मजः Thank you, Lalitama. तस्य हर्म्यस्य मध्यस्थवेश्म चान्यत् सुनिर्मितं बहुनिर्यूह संयुक्तं ददर्श पवनात्मजः राधा कृष्णन जी ब्रह्मणोऽर्थे कृतं दिव्यं दिवि यद्विश्वकर्मणा ब्रह्मणोऽर्थे कृतं दिव्यं दिवि यद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितम् विमानं पुष्पकं नाम सर्वरत्नविभूषितं ब्रह्मणोऽर्थे कृतं दिव्यं दिवि यद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितम् ब्रह्मणोऽर्थे कृतं दिव्यं दिवि यद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितम् परेण तपसा लेभे यत्कुबेरः पितामहात् परेण तपसा लेभे यत्कुबेरः पितामहात्
कुबेरमोजसा जित्वा लेभे तद्राक्षसेश्वरः कुबेरमोजसा जित्वा लेभे तत् राक्षसेश्वरः परेण तपसा लेभे यत्कुबेरः पितामहात् कुबेरमोजसा जित्वा लेभे तत् राक्षसेश्वरः येन तपसा लेभे यत्कुबेरः पितामहात् कुबेरमोजसा जित्वा लेभे तद्राक्षसेश्वरः ईहामृगसमायुक्तः कार्तस्वरहिरण्मयैः ईहामृगसमायुक्तैः कार्तस्वरहिन्मयैः हिरण्मयैः So, ईहामृगसमायुक्तैः स्वरहिरण्मयैः करेक्ट हिरण्मयैः हिरण्मयी सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया सुहृदैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया ईहामृगसमायुक्तैः स्वरहिरण्मयैः सुहृदैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया स्तम्भैः ईहामृगसमायुक्तः कार्तस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया मेरुमन्दरसङ्काशैरुल्लिखद्भिरिवाम्बरम् मेरुमन्दरसङ्काशैरुल्लिखद्विरिवाम्बरम् मेरु मन्दर सङ्काशैः उल्लिखद्भिः इव अम्बरम् लिखद्भिरिवाम्बरम् कूटागा yes go ahead मेरुमन्दरसङ्काशैरुल्लिखद्भिराम्बरम् भिरिवा भिरिवा उल्लिखद्भिराम्बरम् correct yes try again मेरुमन्दरसङ्काशैरुल्लिखद्भिराम्बरम् कूटागारैः शुभागारैः सर्वतः समलङ्कृतम् कूडागारैः शुभागारैः सर्वतः समलङ्कृतम् मेरुमन्दरसङ्काशैरुल्लिखद्भिरिवाम्बरम् कूडागारैः शुभागारैः सर्वतः समलङ्कृतम् मेरुमन्दरसङ्काशैरुल्लिखद्भिरिवाम्बरम् कूटागारैः शुभागारैः सर्वतः समलङ्कृतम् ज्वलनार्कप्रतीकाशैः सुकृतं विश्वकर्मणा ज्वलनार्कप्रतीकाशैः सुहृदं विश्वकर्मणा हेमसोपानयुक्तं च चारुप्रवरवेदिकम् हेमसोपानयुक्तं च प्रवरवेदिकम् ज्वलनार्कप्रतीकाशैः सुकृतं विश्वकर्मणा हेमसोपानयुक्तं च चारुप्रवरवेदिकम् ज्वलनार्कप्रतीकाशैः सुकृतं विश्वकर्मणा हेमसोपानयुक्तं च चारुप्रवरवेदिकम् जालवातायनैर्युक्तं काञ्चनैः स्फाटिकैरपि जालवादायनैर्युक्तं काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रवरवेदिकम् इन्द्रनीलमहानीलमणिप्रवरवेदिकम्
जालवातायनैर्युक्तं काञ्चनैस्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रभरवेदिकम् जालवातायनैर्युक्तं काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रवरवेदिकं विद्रुमेण विचित्रेण मणिभिश्च महाधनैः विद्रुमेण विचित्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितम् निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितं विद्रुमेण विजेत्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितम् विद्रुमेण विचित्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितम् चन्दनेन च रक्तेन तपनीयनिभेन च चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तमादित्यतरुणोपमम् सुपुण्यगन्धिना युक्तमादित्यतरुणोपमं चन्दनेन च रक्तेन तपनीयानिभेन च सुपुण्यगन्धिना मादित्यतरुणोपमम् Yuktam Aditya. So when we break them, we should start with Aditya. Doesn't mind. Chandanena cha raktena tapaniya nibhena cha supunyagandhina yuktam aditya tarunopamam ऊटागारैर्वराकारैर् विविधैः समलङ्कृतम् कूडागारैर्वराकारैर्विविधैः समलङ्कृतम् विमानं पुष्पकं दिव्यमारुरोह महाकपिः विमानं पुष्पकं दिव्यमारुरोह महाकपिः No, one more line for the 19th. कूडागारैर्वराकारैर्विविधैः समलङ्कृतं विमानं पुष्पकं दिव्यमारुरोह महाकपिः I said one more line for 19th. तत्रस्थः सर्वतो गन्धं पानभक्ष्यान्न सम्भवम् तत्रस्थः सर्वतो गन्धं पानभक्ष्यान्न सम्भवम् दिव्यं सम्मूर्छितं जिघ्रन् रूपवन्तमिवानिलम् दिव्यं सम्मूर्छितं जिघ्रन् रूपवन्तमिवानिलम् सगन्धस्तं महासत्त्वं बन्धुर्बन्धुमिवोत्तमम् सगन्धस्तं महासत्त्वं बन्धुर्बन्धुर्मिवोत्तमम् which one? Divyam Sammur. No, that before that was that line for the 19th. There were 3 verses for that, so 3 lines. तत्रस्थ सर्वदो गन्धं पानभक्ष्यान्यसम्भवं दिव्यं सम्मूर्छितं जिघ्रन् रूपवन्तमिवानिलं सगन्धस्तं महासत्त्वं बन्धुर्बन्धुर्मिवोत्तमम् Thank you, Radhakrishnan ji. तत्रस्थः सर्वतो गन्धं पानभक्ष्यान्न सम्भवम् दिव्यं सम्मूर्छितं जिघ्रन् रूपवन्तमिवानिलम् सगन्धस्तं महासत्त्वं बन्धुर्बन्धुमिवोत्तमम्. For 5 minutes we can continue. If we do little more verses, we can plan to complete the chapter next week. Tataji, just for few verses towards the end, can you finish? Ita ehityuvachev tatra yatra स रावणः इत एहीत्युवाचेव तत्र यत्र स रावणः तस्तां प्रस्थितः शालां ददर्श महतीं शिवाम् ततस्तां प्रस्थितः शालां ददर्श महतीं शिवाम्
इत एहीत्युवाचेव तत्र यत्र स रावणः ततस्तां प्रस्थितः शालां ददर्श महतीं शिवाम् इत एहीत्युवाचेव तत्र यत्र स रावणः ततस्तां प्रस्थितः शालां ददर्श महतीं शिवाम् रावणस्य महाकान्तां कान्तामिव वरस्त्रियम् रावणस्य महाकान्तां कान्तामिव वरस्त्रियम् मणिसोपानविकृतां हेमजालविराजिता मणिसोपानविकृतां हेमजालविराजितां रावणस्य महाकान्तां कान्तामिव वरस्त्रियम् मणिसोपानविकृतां हेमजालविराजिताम् रावणस्य महाकान्तां कान्तामिव वरस्त्रियम् मणिसोपानविकृतां हेमजालविराजितां स्फाटिकैरावृततलां दन्तान्तरितरूपिका स्फाटिकैरावृततलान् दन्तान्तरितरूपिकाम् मुक्ता वज्रप्रवालैश्च रूप्य चामीकरैरपि मुक्ता वज्रप्रवालैश्च रूप्य चामीकरैरपि स्फाटिकैरावृततलान् दन्तान्तरितरूपिकाम् मुक्ता वज्रप्रवालैश्च रूप्य चामीकरैरपि स्फाटिकैरावृततलान् दन्तान्तरितरूपिकां मुक्ता वज्रप्रवालैश्च रूप्य चामीकरैरपि विभूषितां मणिस्तम्भैः सुबहुस्तम्भभूषिताम् विभूषिता मणिस्तम्भैः सुबहुस्तम्भभूषिताम् अगेन सुबहु विभूषिता मणिस्तम्भैः सुबहुस्तम्भभूषिताम् समैरुजुभिरत्युच्चैः समन्तात्सु विभूषितैः समैर्जुभिरत्युच्चैः समन्तात्सु विभूषितैः विभूषिता मणिस्तम्भैः सुबहुस्तम्भभूषिता Subahu is happening Subahu. Oh, sorry. विभूषिता मणिस्तम्भैः सुबहुस्तम्भभूषितां समैर्जुभिरत्युच्चैः समन्तात्सु विभूषितैः विभूषिता मणिस्तम्भैः सुबहुस्तम्भभूषितां समैरुजुभिरत्युच्चैः समन्तात्सु विभूषितैः स्तम्भैः पक्षैरिवात्युच्चैर्दिवं सम्प्रस्थितामिव स्तम्भैः पक्षैरिवात्युच्चैः दिवं सम्प्रस्थितामिव महत्या कुथयास्तीर्णां पृथिवीलक्षणाङ्कया महत्या कुथयास्तीर्णां पृथिवीलक्षणाङ्कया स्तम्भैः पक्षैरिवात्युच्चैः दिवं सम्प्रस्थितामिव महत्या कुथयास्तीर्णां पृथिवीलक्षणाङ्कया स्तम्भैः पक्षैरिवात्युच्चैर्दिवं सम्प्रस्थितामिव महत्या कुथयास्तीर्णां पृथिवीलक्षणाङ्कया पृथिवीमिव should we go ahead? Yeah, maybe one or two more. पृथिवीमिव विस्तीर्णां सराष्ट्रगृहशालिनी पृथिवीमिव विस्तीर्णां सराष्ट्रगृहशालिनीम् नादिता मत्तविहगैर्दिव्यगन्धादिवासिता नादितां मत्तविहगैर्दिव्यगन्धाधिवासितां पृथिवीमिव विस्तीर्णां सराष्ट्रगृहशालिनीं नादितां मत्तविहगैर्दिव्यगन्धाधिवासिताम्
पृथिवीमिव विस्तीर्णां सराष्ट्रगृहशालिनीं नादितां मत्तविहगैर्दिव्यगन्धादिवासितां परर्घ्यास्तरणोपेतां रक्षोधिपनिषेविता. Varshaji, I have it as paradhya. Is it dhya or ghya? घ्या परर्घ्या. Pararghya is it? Okay. परर्घ्यास्तरणोपेतां रक्षोधिपनिषेविताम् धूम्रामगुरुधूपेन विमलां हंस पाण्डुराम्. धूम्राम गुरुधूपेन विमलां हंस पाण्डुराम् परार्घ्यास्तरणोपेतां रक्षोधिपनिषेविताम् धूम्राम गुरुधूपेन विमलां हंस पाण्डुराम् परर्घ्यास्तरणोपेतां रक्षोधिपनिषेविताम् धूम्रामगुरुधूपेन विमलां हंस पाण्डुराम् पत्रपुष्पोपहारेण कल्माषीमिव सुप्रभा. पत्रपुष्पोपहारेण कल्माषीमिव सुप्रभाम् मनसो मोदजननीं वर्णस्यापि प्रसादिनी. मनसो मोदजननीं वर्णस्यापि प्रसादिनीम् पत्रपुष्पोपहारेण कल्माषीमिव सुप्रभाम् मनसो मोदजननीं वर्णस्यापि प्रसादिनीम् पत्रपुष्पोपहारेण कल्माषीमिव सुप्रभाम् मनसो मोदजननीं वर्णस्यापि प्रसादिनीं तां शोकनाशिनीं दिव्यां श्रियः सञ्जननीमिव. तां शोकनाशिनीं दिव्यां श्रियः सञ्जननीमिव इन्द्रियाणीन्द्रियार्थैस्तु पञ्चभिरुत्तमैः. इन्द्रियाणीन्द्रियार्थैस्तु पञ्चभिरुत्तमैः तां शोकनाशिनीं दिव्यां श्रियः सञ्जननीमिव इन्द्रियाणीन्द्रियार्थैस्तु पञ्चभिरुत्तमैः तां शोकनाशिनीं दिव्यां श्रियः सञ्जननीमिव इन्द्रियाणीन्द्रियार्थैस्तु पञ्चभिरुत्तमैः तर्पयामास मातेव तदा रावणपालिता. तर्पयामास मातेव तदा रावणपालिता कोऽयं देवलोकोऽयमिन्द्रस्यापि पुरी भवेत्. स्वर्गोऽयं देवलोकोऽयमिन्द्रस्यापि पुरी भवेत् सिद्धिर्वेयं परा हि स्यादित्यमन्यत मारुतिः. सिद्धिर्वेयं परा हि स्यादित्यमन्यत मारुतिः तर्पयामास मातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयमिन्द्रस्यापि पुरी भवेत् सिद्धिर्वेयं परा हि स्यादित्यमन्यत मारुतिः. Thank you, Dattaji. तर्पयामास मातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयमिन्द्रस्यापि पुरी भवेत् सिद्धिर्वेयं परा हि स्यादित्यमन्यत मारुतिः. With this grace, we could do so much. So probably next week we can complete this and get into the next chapter as well. We'll leave for daily Gita. We'll in today's session. With this Krupa, we could see about 3 sargas view. Please do read the meaning and come next time so that the flow of thought, enjoying the Sanskrit of how Valmiki ji has written those sargas, it's really beautiful. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya
पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् श्री सीतारामचन्द्रार्पणमस्तु Hari Om everyone. Thank you for joining. See you on next week. Hari Om, Varshaji. Thank you. Thank you, Varshaji. Hari Om Vachanti. Hari Om Thank you, sweet. Varshaji. Thank you, Ji. Hari Om darling. Next week join early so that I can hear you. Today I have to leave for That's all daily right. lesson. Okay, sir. Okay, okay, ma'am. Okay, Okay, darling. Hari Om. Hari Om, my He dear. came to see his Taranya. Oh, so sweet. Okay, I'll leave now because daily Gita has to start. Love you, my dearies. Love you, Saranya. Hari Om.